नमो नमः। अस्याम् EPG संस्कृतपाठशालायां सर्वेषाम् अत्र भवतां स्वागतम्। अहमस्मि राधावल्लभः त्रिपाठी। पत्रं यदस्माभिः अत्र अध्येतव्यं तस्य नाम वर्तते भाषा संस्कृतिः इतिहासश्च। एतत् पत्रान्तर्गतं भारतीयस्य इतिहासस्य विशदम् अध्ययनम् अस्माभिः करणीयम्। तत्रापि संस्कृतसाहित्ये इतिहासस्य निरूपणं कथं सञ्जातम् इति अस्माभिः चिन्तनीयं वर्तते। संस्कृतसाहित्यस्य महती परम्परा वर्तते, तत्र इतिहासस्यापि विमर्शः विहितः। किन्तु आधुनिके दृष्टिकोणे अथवा आधुनिकाः यम् इतिहासम् आमनन्ति तादृशः इतिहासः संस्कृतपरम्परायां वर्तते, अथवा इतिहास इति पदेन विशिष्टः कश्चन अभिप्रायः अस्माकं कवीनां चिन्तकानां वर्तते यत् संस्कृतपरम्परायां प्रतिफलितम् इति अस्माभिः विचारः करणीयः। अत एव पूर्वं तु भारतीयस्य इतिहासस्य विमर्शारम्भे इतिहासस्य का अवधारणा संस्कृतपरम्परायां प्रतिफलिता वर्तते, कः इतिहासः अस्माकं मतेन इति विचारं करिष्यामः। अनन्तरं च सः इतिहासः कथं संस्कृतसाहित्ये प्रकटीकृतः वर्तते इति विचारं वयं करिष्यामः। अस्मिन् पाठ्यांशे ये विषयाः अस्माभिः अध्येयाः सन्ति तेषु प्रथमं तु इतिहासस्य स्वरूपं, पाश्चात्येषु यः इतिहासः इति कथ्यते अथवा हिस्ट्री इति आङ्ग्लभाषायां यत् पदं वर्तते तत् तुलनया अस्मत्परम्परायां किं तारतम्यं वर्तते इतिहासस्य अवधारणायाः। अनन्तरं सः इतिहासः कुत्र कुत्र विचारितः, कथं तस्य विचारः कृतः वेदेषु पुराणेषु इति वयं विचारं करिष्यामः। विशिष्य रामायणं महाभारतं च एतत्तु इतिहासपदेनैव अभिधीयते। एतत् काव्यद्वयम् आर्षकाव्यद्वयं वा इतिहास इत्यपि उच्यते। अत एव रामायणे महाभारते कथम् इतिहासस्य निरूपणं जातम् इत्यपि अस्माभिः विचारविषयः वरीवर्ति। अनन्तरं च आधुनिकदृष्ट्यापि यः इतिहासः कथ्यते सः इतिहासः कुत्र कुत्र वेदेषु पुराणेषु प्रतिफलितः प्रकटीकृतः इति अस्माभिः अत्र विचारणीयः वर्तते। कः तावत् इतिहासः, तस्य किं तावत् लक्षणं, निरुक्तिगतं लक्षणं किं तस्य वर्तते इति अस्माभिः अत्र विचारः विधीयते। इतिहासस्य काचन भारतीया धारणा वर्तते। पाश्चात्यपरम्परासु विद्यमानया धारणया इयं धारणा विशिष्टा वरीवर्ति। इतिहासशब्दः आङ्ग्लभाषायां हिस्ट्री इति शब्दस्य कृते यद्यपि सम्प्रति प्रयुज्यते, किन्तु प्राचीने संस्कृतसाहित्ये इतिहासशब्दः केवलं हिस्ट्री इति विषयमेव न द्योतयति, अपि तु ततो व्यापकतरम् अर्थमयं शब्दस्तत्र प्रकटीकरोति। वस्तुतः संस्कृतसाहित्ये इतिहासस्य निरूपणं भारतीयकालबोधेन प्रभावितम् इति वक्तुं शक्यते। अत एव कालस्य किं स्वरूपम् इति अस्माभिः प्रथमं भारतीयतत्त्वचिन्तनदृष्ट्या विचारणीयं वर्तते। तेन भारतीयकालबोधेन इतिहासस्य प्रतिपादनं कथं प्रभावितम् इति अस्माभिः अनन्तरं विचारः करिष्यते। प्राचीनतमः यः उल्लेखः कालस्य विषये वर्तते स वर्तते अथर्ववेदे। तत्र सूक्तद्वयं वर्तते। काल एव तत्र देवः वर्तते। कालस्य स्वरूपं तत्र द्वयोः सूक्तयोः अथर्ववेदे विशिष्य प्रतिपादितम्। ऊनविंशतितमे अध्याये 53तमे 54तमे च सूक्ते कालम् अधिकृत्य तत्र गहनः विचारः ऋषिभिः विहितः। कालो यश्वो वहति सप्तरश्मिः सहस्राक्षो यजिरो भूरिरेताः तमारोहन्ति कवयो विपश्चितः तस्य चक्रा भुवनानि विश्वा इति क्रमेण कालस्य चक्राकारगतिः या वर्तते तस्याः गतेः निरूपणं कृतम्। अनन्तरं च तस्य चक्रा भुवनानि विश्वा, तस्य तीव्रगत्या यथा रथः धावति तथा कालः धावति, कालरूपी अश्वः धावति, समस्तानि भुवनानि तस्य रथस्य चक्राणि सन्ति इति दिक्कालयोः तत्र सम्बन्धः ऋषिणा प्रतिपादितः।
अखण्डकालस्य अवधारणा, कालस्य यद् अखण्डं रूपं तदपि अत्र विचारितं। स एव पिता अभवत्, तस्य समस्तानि भूनानि पुत्राणि सन्ति इत्यपि कथितं। सखण्डकालस्य अवधारणा वर्तते, साप्यत्र प्रतिपादिता। अतएव अस्माकं परम्परायां कालस्य विशिष्टं किमपि स्वरूपं वर्तते, तत्र तस्य कालस्य गतिः ऐकरेखिकी गतिर्न भवति। यथा पाश्चात्यजीवनबोधे कालस्य गतिः प्रायशः एकरेखया प्रवर्तते, अस्माकं कालबोधे कालस्य गतिः एकया रेखया अग्रे नैव याति। क्वचित् चक्राकारगतिः, क्वचित् शङ्खवलयाकारगतिः इति विविधाः गतयः कालस्य भवन्ति। तेन एक एव कालः न भवति, नानास्तराणि कालस्य ऋषिभिः अस्माकं चिन्तकैः विचारितानि। अस्माकम् इतिहासनिरूपणेऽपि कालस्य यत् स्वरूपं जटिलं सम्मिश्रितं बहुविधं यत् स्वरूपं कालस्य अस्माकं ऋषीणां चिन्तने परापतितं, तत् इतिहासनिरूपणेऽपि वयम् अवलोकयामः। अतः यथा आधुनिक हिस्ट्री विषयान्तर्गतम् इतिहासः निरूप्यते, तथाविधः इतिहासः वेदेषु पुराणेषु कामं न प्राप्येत, किन्तु ततोपि व्यापकतरः इतिहासः कालस्य यद् आवर्तनं विवर्तनं चक्राकार परिवर्तनं यद्वर्तते तद्दृष्ट्या चतुर्युगाणाम् इतिहासः अस्माकं संस्कृतसाहित्यपरम्परायां प्राप्येत। तत्र कालस्य ऐकरेखिकी गतिः निरस्ता इति तु न। राज्ञां वंशावलयः तत्र सन्ति, आधुनिकदृष्ट्या यः इतिहासः सोऽपि वर्तते, किन्तु ततोपि व्यापकतरः इतिहासः अस्मत्परम्परायां प्रतिपादितः इति वयं वक्तुं शक्नुमः। एकस्मिन् काले नाना कालाः विश्राम्यन्ति, अतएव कालस्य एकमेव रूपं न भवति। एतेषां नानाकालानां दृष्ट्या संस्कृतसाहित्ये इतिहासनिरूपणं समजायत। एतस्य निदर्शनं दातुं शक्यते यथा योगवसिष्ठे कथासु एका घटना एकस्मिन् दिग्वलये भवति, सा एव घटना अपरस्मिन् दिग्वलये भवति। अस्मिन् दिग्वलये कति युगाः व्यतीताः इति न ज्ञायते, अपरस्मिन् दिग्वलये कालः तथा न व्यतीतम् इति दिक्कालयोः यत् सापेक्षं वर्तते, सापेक्षता या वर्तते, तस्याः निरूपणम् अस्माकम् आख्यानद्वारेण पुराकथासु प्रतिपादितं वर्तते। यैः ऐतिहासिकैः आख्यानद्वारेण इतिहासलेखनं कृतं, तैरपि अस्याः कालस्य अवधारणायाः प्रतिपादनं तत्र रक्षितं वर्तते। एतदनन्तरं वयम् इतिहासस्य कुत्र कुत्र उल्लेखः अस्माकं परम्परायां प्राचीनसाहित्ये वा वर्तते इति विचारयामः। तत्र अथर्ववेदे एव तावत् यथा तत्र कालस्य विषये सूक्तद्वयं वर्तते, तथैव प्राचीनतमस्य इतिहासस्य तत्र स्वरूपं निरूपितं। न केवलं स्वरूपं निरूपितम्, इतिहासशब्दस्यापि प्रयोगः ऋषिभिः तत्र कृतः। वेदेषु यथा मन्त्राः ऋषिभिः दृश्यन्ते स्म, तथैव तत् समवर्तिसाहित्यं लौकिकं साहित्यमपि वेदानां संहितानां रचनाकाले विरच्यते स्म। गाथा, नाराशंसी, इतिहासः, पुराणं च इति चतस्रः विधाः तत्र वेदेष्वेव लौकिकसाहित्यस्य लोकप्रियसाहित्यस्य वा सूचिताः सन्ति। अथर्ववेदे यद् उद्धरणम् अत्र मया प्रदीयते भवतां पुरः, तस्मिन् उद्धरणे गाथा, नाराशंसी, इतिहासः, पुराणं च इति चतस्रः विधाः तत्र ऋषिणा सूचिताः सन्ति। तत्र सूचितं वर्तते यत् चतुर्भ्यः वेदेभ्यः सह एताः अपि विधाः लोकप्रियाः सन्ति। तो परमपुरुषस्य अनुवर्तनम् एताभिः विधाभिरपि क्रियते। यथा वेदैः परमपुरुषस्य अनुवर्तनं क्रियते, तथैव एताभिरपि विधाभिः परमपुरुषस्य अनुवर्तनं क्रियते इति तत्र ऋषि कथयति। ते तद्भवन्तः अवलोकयन्तु। अस्मिन् अथर्ववेदीये मन्त्रे कथम् इतिहासस्य तत्र ऋषिभिः प्रतिपादनं कृतं। स बृहतीं दिशमनुव्यचलत् तमितिहासः पुराणं च गाथाश्च नाराशंसीश्चानुव्यचलन्। इतिहासस्य च वै पुराणस्य च गाथानां च नाराशंसीनां च प्रियं धाम भवति य एवं वेद। अत्र अस्माभिः एतदपि अवधेयं यत् भवन्तः पश्यन्ति इतिहासः पुराणं च इति उभयत्र एकवचनं प्रदत्तं वर्तते ऋषिणा। अतएव एक एव इतिहासः वर्तते, एकमेव च पुराणं वर्तते। गाथाश्च नाराशंस्यश्च बह्व्यः सन्ति इत्यपि सूचितम्। अतएव नानागाथाः गीयन्ते। नाराशंसी अपि काव्यं वर्तते। नरं शंसति इति नाराशंसी। कस्यचित् नरस्य निरूपणं, तस्य चरितं वा निरूपणं वा क्रियते काव्ये, तत् काव्यं नाराशंसी काव्यं भवति।
गाथा अपि लौकिकं काव्यं वर्तते, तत्र किमपि लौकिकं वृत्तं प्रस्तूयते, तद् गाथाः नाना सन्ति, नाराशंस्यः नाना सन्ति, इतिहासः एकः वर्तते, पुराणम् एकः वर्तते इति अत्र सूचितं वर्तते। अपरमपि उद्धरणं यत् इतिहासस्य विषये प्राप्यते तद् बृहदारण्यकोपनिषदि प्राप्यते। एतद् उद्धरणं भवन्तः अवलोकयन्तु। तस्य महतो भूतस्य निःश्वसितमेतद् यद् ऋग्वेदो यजुर्वेदः सामवेदः इतिहासः पुराणं च। अत्रापि चतुर्भ्यो वेदेभ्यः साकम् इतिहासः पुराणं च इति महतो भूतस्य परमपुरुषस्य निःश्वसितम् इति कथितम्। अत एव अस्माकं परम्परायाम् इतिहासः सान्तः न वर्तते, इतिहासः अनादिर्वर्तते। यथा वेदाः अनन्ताः सन्ति, अनादिनिधनाः सन्ति, तथैव अस्माकम् इतिहासोऽपि अनादिनिधनः वरीवर्ति इतिहासदृष्टिः अस्माकं ऋषीणां वर्तते। नाराशंस्यः नैकत्र वर्णिताः सन्ति ऋग्वेदे, गाथाः अपि तत्र वर्णिताः सन्ति। तत्र बहवः उल्लेखाः गाथानां नाराशंसीनां च संहितासु विशिष्य ऋग्वेदे प्राप्यन्ते। कैः कविभिः गाथाः रचिताः तेषामपि उल्लेखः तत्र प्राप्यते। विशिष्य भृग्वङ्गिरसऋषयः गाथाकाराः इतिहासकाराः इति तत्र ज्ञायन्ते। तथैव विश्वामित्रोऽपि गाथाकारः वर्तते। आधुनिकः इतिहासकारः वर्तते VS पाठकमहोदयः, तस्य एतद् मतं वर्तते यद् गाथां रचयति इति गाथिन्। तो गाथिन् इत्यस्यैव तद्भवः गाधिन् इति वर्तते। तो विश्वामित्रः गाधिवंशभवः आसीत्, गाथाकर्तृत्वादेव तत्र गाथिन् गाधिन् इति संज्ञा तस्य गोत्रस्य बभूव इति तस्य चिन्तनं वर्तते। अत एव बहवः ऋषयः तादृशाः आसन् ये गाथां प्रणयन्ति स्म, गाथाकाराः अभवन्। बहुभिः ऋषिभिः कविभिर्वा नाराशंस्यः प्रणीयन्ते स्म। तत्र गाथासु नाराशंसीषु इतिहासस्य प्राचीनतमं स्वरूपं विलसति इति वयं वक्तुं शक्नुमः। एतेन इतिहासस्य काचन सामग्री वैदिककाले एव प्रास्तूयत इति अस्माभिः ज्ञातुं शक्यते। गाथानां नाराशंसीनां च रचनया इतिहासस्य प्राचीनतमं निदर्शनं वयम् अस्माकं संस्कृतसाहित्यपरम्परायां प्राप्तुं शक्नुमः। अनन्तरं च अस्माभिः विचारः क्रियते यद् के अवसराः आसन् गाथानां नाराशंसीनां च प्रस्तुतीकरणाय। वेदमन्त्राणां विनियोगस्तु यज्ञेषु भवति, किन्तु अन्येषु अवसरेषु गाथानां गायनमपि भवति। विवाहेषु, उत्सवेषु, माङ्गलिकेषु आयोजनेषु गाथाः नाराशंस्यश्च प्रस्तूयन्ते। कस्यचित् राज्ञः प्रशंसायामपि नाराशंसीनां तत्र पाठः भवति, गायनं वा भवति। एतासां गाथानां नाराशंसीनां च कथं गायनं पाठो वा भवेत् इति ब्राह्मणग्रन्थेषु विशिष्य शतपथब्राह्मणे, गोपथब्राह्मणे, तैत्तिरीये ब्राह्मणे च उल्लेखः प्राप्यते। बह्व्यः गाथाः एतेषु ब्राह्मणग्रन्थेषु उद्धृताः सन्ति। एवमेव इतिहासस्य प्रवर्तनं जातं गाथानां नाराशंसीनां च रचनया, तथैव पुराणेनापि इतिहासस्य सम्बन्धः वर्तते। इतिहासः पुराणं च पञ्चमो वेदः इति वस्तुतः अस्माकं परम्परा वर्तते। क्वचित् तु पुराणमेव इतिहास एव पुराणम् इत्यपि आम्नायते। पुराणे च इतिहासः अनुस्यूतः वर्तते, यतोहि पुराणस्य यद् लक्षणं वर्तते तल्लक्षणं तु सर्गश्च प्रतिसर्गश्च वंशो मन्वन्तराणि च वंशानुचरितं चेति पुराणं पञ्चलक्षणम्। एतत् पञ्चलक्षणं पुराणस्य सर्वथा भवद्भिः अवधेयम्। एतेन अस्मत्परम्परायां पुराणान्तर्वर्ती यः इतिहासः तस्य अस्माभिः बोधः कर्तुं शक्यते। सर्गः सृष्टिः कथं जाता इति तत्र प्रतिपादनं, प्रतिसर्गः अनन्तरं च पुनः सृष्टिः कथं जाता इति तत्र प्रतिपादनं, वंशः आद्यः वंशः कथं आमनोः प्रवर्तितः इति तत्र, मन्वन्तराणि अनन्तरं यद् अन्ये मनवः अभवन् तेषां कथं वंशः प्राचलत्, अनन्तरं च वंशानुचरितं। नानाक्षत्रियाः ये आमनोः तत्र राज्यं कुर्वन्ति स्म, क्षत्रियराजानः, तेषाम् अनुचरितम् इति इतिहास एव एतेषु पञ्चसु लक्षणेषु वस्तुतः विश्रान्तः इति वयं वक्तुं शक्नुमः। अनन्तरं च व्युत्पत्तिदृष्ट्या अस्माकं दार्शनिकैः चिन्तकैर्वा इतिहासस्य निरूपणं कृतं तद्विषये वयं किञ्चित् चिन्तनं कुर्मः। को नाम इतिहासः इति ह आस इति व्युत्पत्त्या इति एवं ह निश्चयेन आस आसीत्, एतत् एवं निश्चयेन जायमानम् आसीत् इति व्युत्पत्त्या इतिहासशब्दः कथम् अस्माकं सृष्टिः प्रादुर्बभूव, के अत्र राजानः
मानवाः कथं व्यवहरन्ति स्म इति समग्रम् अपि यत्र ऐतिह्यम् अस्माकं जातेः, अस्माकं देशस्य, राष्ट्रस्य, अस्माकं समाजस्य समग्रम् ऐतिह्यं यत्र वर्ण्यते, अतीतकाले यः आसीत् अस्माकं प्रसङ्गः, अस्माकं जीवनं सोऽपि यत्र वर्ण्यते, सम्प्रति यद्वर्तते सोऽपि यत्र वर्ण्यते, आगामिनि काले च यथा भविष्यति सोऽपि तत्र वर्ण्यते इति इतिहासस्य किमपि अत्यन्तमेव विपुलं विशदं च रूपम् अस्माकं विचारकाणां द्रष्टुं वर्तते। तदेव व्युत्पत्त्यापि ते सूचयन्ति। अभिनवगुप्तेन इतिहासः कः इति तत्र अभिनवभारत्यां नाट्यशास्त्रटीकायां प्रतिपादितं। तद् उद्धरणं भवन्तः सम्यक् अवलोकयन्तु। अभिनवगुप्तः प्राह इतिहासोपदेशकरूपं सप्रभेदम् इति रेवमर्थे प्रत्यक्षनिर्देशं द्योतयति। हः इह शब्दे आगमः। एवं प्रकाराः प्रत्यक्षपरिदृश्यमानाः आगमिकार्थाः कर्मफलसम्बन्धस्वभावा यत्र आसते तेनेतिहासेन सह इति नाट्यशास्त्रे अभिनवगुप्तेन प्रोक्तम्। अत्र प्रत्यक्षायमानता अभिनवगुप्तपादाचार्येण सूचिता यत् इतिहासे तथा वर्णनं भवति यत् नानाघटनाः, नानाप्रसङ्गाः, वंशानुचरितं सर्वं प्रत्यक्षायमानं भवति, प्रत्यक्षमेव वर्ण्यते। एतल्लक्षणं रामायणे महाभारते च सर्वथा सङ्घटते इति वयं पश्यामः। तथैव पुराणेषु यः इतिहासः वर्ण्यते तत्रापि प्रत्यक्षायमानता नानाप्रसङ्गानाम् अस्माभिः अवलोक्यते। एवम् इतिहासस्य किमपि विशिष्टं स्वरूपम् अस्माकं परम्परायां वर्तते। अनन्तरं च इतिहासस्य अन्यैः आचार्यैः यत् प्रतिपादनं कृतं तत्र काव्यमीमांसायाम् इतिहासस्य पुराणेन सह सम्बन्धं, पुराणान्तर्वर्तित्वं च राजशेखरेण प्रतिपादितं। तत्र वेदाख्यानोपनिबन्धनप्रायं पुराणम् अष्टधा यदाहुः राजशेखरः कथयति। सर्गः, प्रतिसंहारः, कल्पो, मन्वन्तराणि, वंशविधिः, जगतो यत्र निबद्धं तद्विज्ञेयं पुराणमिति पुराणस्यैव प्रविभेदः इतिहासः इति एकं मतमपि राजशेखरेण उद्धृतं। सः इतिहासः द्विधा। अस्मिन् उद्धरणे भवन्तः अवलोकयन्तु यद् भेदद्वयम् इतिहासस्य राजशेखरेण प्रतिपादितं। परक्रिया पुराकल्पः इतिहासगतिर्द्विधा स्यादेकनायका पूर्वा द्वितीया बहुनायिका। एवं द्विविधः तावत् इतिहासः भवति परक्रिया पुराकल्पः इति नामद्वयेन। परक्रियायाम् एकः नायकः, पुराकल्पे च बहवः नायकाः इति तत्र रामायणं प्रथमस्य उदाहरणं, महाभारतं द्वितीयस्य उदाहरणं। तो इतिहासस्य लेखनम्, इतिहासस्य रचना द्विविधं कर्तुं शक्यते। एकस्य नायकस्य चरित्रं वर्ण्यते तत्तु परक्रिया इति इतिहासः। बहूनां नायकानां चरित्रं वर्ण्यते इति पुराकल्प इति इतिहासः इति अस्मत्परम्परायाम् इतिहासस्य किमपि विशिष्टं स्वरूपं वर्तते। अनन्तरं च को नाम इतिहासः अथवा किं वैशिष्ट्यम् इतिहासस्य पुराणस्य च इति वर्णितं न्यायसूत्रभाष्ये वात्स्यायनेन। एतदपि उद्धरणं भवन्तः सम्यक् पठन्तु। तत्र वात्स्यायनः प्राह यज्ञो मन्त्रब्राह्मणस्य लोकवृत्तम् इतिहासपुराणस्य लोकव्यवहारव्यवस्थापनं धर्मशास्त्रस्य च विषयः। अत्र एतेषां मन्त्रब्राह्मण इतिहासपुराण धर्मशास्त्राणां वस्तुतः कः विषयः, किं च प्रयोजनम् इति न्यायभाष्यकारेण प्रतिपादितं। तत्र इतिहासपुराणयोः विषयः लोकवृत्तम् इति तेन कथितम्। अतएव लोकस्य वृत्तं, समग्रं वृत्तं यत्र वर्ण्यते तदेव पुराणं, तदेव च इतिहास इति पदेन ज्ञाप्यते इति वयं वक्तुं शक्नुमः। अनन्तरं महाभारतेपि इतिहासस्य विस्तरशः निरूपणं कृतम्। इतिहासः किं, को नाम इतिहासः इति निरूपणं महाभारते विस्तरेण विहितं। तत्र इतिहासस्य विशदा व्याख्या अपि महर्षिणा व्यासेन महाभारते विहिता। एतदपि उद्धरणं भवद्भिः सम्यक् अवधेयम्। महाभारते उच्यते आचख्युः कवयः केचित् सम्प्रत्याचक्षते परे आख्यास्यन्ति तथैवान्ये इतिहासमिमं भुवि धर्मे चार्थे च कामे च मोक्षे च भरतर्षभ यदिहास्ति तदन्यत्र यन्नेहास्ति न तत्क्वचित् सम्भूता बहवो वंशा भूतसर्गाः सविस्तराः भूतस्थानानि सर्वाणि रहस्यं विविधं च यत् वेदयोगं सविज्ञानं धर्मोऽर्थः काम एव च धर्मकामार्थशास्त्राणि शास्त्राणि विविधानि च लोकयात्रा विधानं च सम्भूतं दृष्टवान् ऋषिः इतिहासाः सवैयाख्याः विविधाः श्रुतयोऽपि च ये सर्वमनुक्रान्तमुक्तं ग्रन्थस्य लक्षणं विस्तीर्येतन्महज्ज्ञानं ऋषिः संक्षेपमब्रवीत्। एतत् अत्र वयं पश्यामः महाभारते यदि इतिहासस्य पुरुषार्थचतुष्टयेन सम्बन्धः तैः ज्ञापितः। इतिहासस्य कीदृशं विस्तृतं स्वरूपं वर्तते,
लोकयात्रा तत्र निरूप्यते, नानाशास्त्राणामपि तत्र समवायः भवति इति व्यासेन इतिहासस्य स्वरूपं निरूपयता सम्यक् तत्र प्रतिपादितं वर्तते। अनन्तरं रामायणेपि इतिहासस्य प्रत्यक्षायमानता निरूपिता। रामायणं नाम आख्यानं वर्तते, इतिहासः तत्र वर्तते, तस्य वैशिष्ट्यं ज्ञापयता आदिकविना कथितं। एतदपि उद्धरणम् अवलोकनीयं। चिरनिवृत्तमप्येतत् प्रत्यक्षमिव दर्शितं। यत् चिरनिवृत्तमासीत् तत् प्रत्यक्षमेव वर्णितम् इति वस्तुतः रामायणस्य यद् वैशिष्ट्यं तदेव इतिहासस्यापि वैशिष्ट्यं वर्तते। अनन्तरम् इतिहासस्य अध्ययनपरम्परा अस्माकं गुरुकुलेषु कीदृशी आसीत्। संस्कृतपरम्परायाम् अध्ययनविषयः इतिहासः आसीत्। कथं च तस्य अध्ययनं जायते स्म इति अस्माभिः इदानीं विचारणीयं वर्तते। आवैदिककालात् इतिहासस्य अध्ययनम् अध्यापनं गुरुकुलेषु आश्रमेषु च भवति स्म। उपनिषत्सु इतिहासपुराणयोः कृते आख्यानम् इति संज्ञा व्यवहृता वर्तते। आख्यानम् इति विषयः यथा चतुर्णां वेदानाम् अध्ययनम् अध्यापनं च भवति स्म गुरुकुलेषु आश्रमेषु, तथैव आख्यानस्यापि पञ्चमवेद इति कृत्वा तस्य अध्ययनम् अध्यापनं च उपनिषत्काले गुरुकुलेषु विधीयते स्म। छान्दोग्ये उपनिषदि उक्तम्। एतदपि उद्धरणं भवद्भिः सम्यक् अध्येतव्यं। छान्दोग्ये उक्तम्, अधीत्य चतुरो वेदान् साङ्गानाख्यानपञ्चमान् वेदान् अध्यापयामास साङ्गानाख्यानपञ्चमान् साङ्गोपनिषदान् वेदान् चतुराख्यानपञ्चमान् इति बहुत्र आख्यानपञ्चमो वेदः। यथा चत्वारो वेदाः तथैव पञ्चमो वेदः आख्यानम् इतिहासः पुराणं वा इति तत्र सूचितं वर्तते। तस्य पञ्चमवेदस्य आख्यानस्य अध्यापनं गुरुभिः विधीयते स्म। उपनिषत्सु गुरुकुलानामपि वर्णनं प्राप्यते। नारदः अध्ययनार्थं सनत्कुमारं जगाम इति छान्दोग्ये उपनिषदि वर्णितं। तत्र नारदः कथयति यत् मया एते विषयाः अधीताः। तत्र ऊनविंशतिविद्यानां तत्र उल्लेखः नारदेन कृतः। तास्व विद्यासु इतिहासविद्या अपि इतिहासः पुराणं च इत्यपि तत्र पञ्चमो वेदः इति कृत्वा वर्णनं कृतम्, उल्लेखो वा विहितः। एतदपि उद्धरणम् अत्र दीयते। ऋग्वेदं भगवोऽध्ययमि, यजुर्वेदं सामवेदम्, अथर्वणं चतुर्थम् इतिहासपुराणं, पञ्चमं वेदानां वेदः, पितृं राशिं देवं निधिं वाकोवाक्यमेकायनं, देवविद्यां ब्रह्मविद्यां भूतविद्यां क्षत्रविद्यां नक्षत्रविद्यां सर्पदेवजनविद्याम् एतत् भगवोऽध्ययमि इति नारदेन तत्र कथितम्। एवम् इतिहासस्य अध्ययनं पञ्चमवेदत्वेन विधीयते स्म। अन्यत्रापि बहुत्र इतिहासस्य अध्ययनम् अध्यापनं पाठः भवति इति महाभारते वर्णितं वर्तते। महाभारते एतद् अनुशासनपर्वणि दानधर्मपर्वणि च उक्तं। ये च इतिहासं प्रयताः श्रावयन्ति द्विजोत्तमान्, ये च भाष्यविदः केचिद् ये च व्याकरणे रताः इति तत्र इतिहासस्य पाठः विधीयते। द्विजोत्तमाः इतिहासं शृण्वन्ति इति तत्र कथितं वर्तते। केवलं चतुर्णां वेदानामेव अध्ययनेन विद्या साङ्गोपाङ्गा न भवति, आख्यानमपि तत्र इतिहासोऽपि तत्र अध्येतव्यः इत्यपि महाभारते उक्तं। यो विद्यात् चतुरो वेदान् साङ्गोपनिषदान् बुध न चाख्यानमिदं विद्यान् नैव स स्यात् विचक्षणः। अत एव इतिहासपुराणयोः अध्ययनम् अस्माकं विद्यापरम्परायाम् अध्ययनपरम्परायां वा अनिवार्यम् अभवत् इति वयं ज्ञातुं शक्नुमः। अर्थशास्त्रे कौटिल्येन त्रयी वर्तते, सा अध्येतव्या। तथैव अथर्ववेद इतिहासवेदौ अपि अध्येतव्यौ इति तत्र उक्तम्। एतदपि कौटिल्यस्य अर्थशास्त्रात् उद्धरणं वर्तते। सामर्यजुर्वेदास्त्रयी अथर्ववेदे इतिहासवेदौ च वेदाः। इत्थं वयं जानीमः यत् अस्माकम् अध्ययनपरम्परायाम् इतिहासस्य अवश्यम् अध्ययनम् अनिवार्यत्वेन भवति स्म। अनन्तरं च मध्ययुगं यावत् प्रायशः दशमशतकं यावत् इतिहासस्य विकासः अध्ययनविषयत्वेन सम्यक् सञ्जातः। कौटिल्येन अर्थशास्त्रे युवराजः राजा वा इतिहासस्य श्रवणम् अवश्यं कुर्यात्। तस्य दिनचर्या तेन यदा निर्धारिता तत्र इतिहासः तेन अपराह्णे अवश्यमेव अध्येतव्यः श्रोतव्यः इति अर्थशास्त्रे उक्तं। शुक्रनीतौ 32 विद्याः वर्णिताः सन्ति। तत्र इतिहासस्य उल्लेखः शुक्राचार्येण विहितः वर्तते। एताः 32 विद्याः गुरुकुलेषु अवश्यमेव पठनीयाः पाठनीयाः इति शुक्राचार्यः तत्र कथयति। तासु विद्यास्वपि इतिहासविद्यायाः तत्र समायोजनं विहितं वर्तते। अतः एतदस्माभिः अध्ययनविषयत्वेन इतिहासस्य कथं समावेशः अस्माकं परम्परायां वर्तते इति न केवलं
पुराणेषु महाभारते रामायणे कौटिल्ये अर्थशास्त्रे वा अध्ययनविषयत्वेन इतिहासस्य सूचना अस्माभिः प्राप्यते। स्मृतिग्रन्थेषु धर्मशास्त्रेष्वपि इतिहासः अवश्यमेव अध्येतव्यः इति तत्र मनुनापि उक्तं। स्वाध्यायं श्रावयेत् पित्रे धर्मशास्त्राणि चैव हि आख्यानानीतिहासांश्च पुराणानि खिलानि च इति तृतीये अध्याये उक्तम्। अत एव इतिहासस्य किमपि गौरवं वर्तते, इतिहासस्य अध्ययनम् अध्यापनं श्रवणं च अवश्यमेव विधीयेत इति तत्र अस्माकं ये धर्मशास्त्रकाराः सन्ति ते अपि स्वीकुर्वन्ति। अनन्तरम् एतत् अस्माभिः इदानीं विचारणीयं वर्तते यद् प्राचीना या इतिहासपरम्परा संस्कृतसाहित्ये प्रतिफलिता वर्तते सा कीदृशी वर्तते। तत्र वेदेषु आख्यानानि सन्ति, यास्केन निरुक्ते ऐतिहासिकाः एवम् आमनन्ति इति मुहुर्मुहुः सूचितम्, आख्यानविदः एवं कथयन्ति इत्यपि तेन सूचितम्। अत एव वेदेषु आख्यानानि सन्ति, ऐतिहासिकाः तत्र इतिहासम् अवलोकयन्ति इत्यपि यास्केन कथितम्। अत एव वेदेषु इतिहासः वर्तते। ये आधुनिकाः अध्येतारः सन्ति ते दाशराजयुद्धं तत्र ऋग्वेदे वर्णितम् इति, कथं तत्र इतिहासः दशभिः राज्ञैः सह सुदासस्य यत् युद्धं जातं तत्र कीदृशः इतिहासः ऋग्वेदे वर्णितः इति ते गवेषयन्ति। विस्तरेण तत्र ऋग्वेदे इतिहासस्य निरूपणं दाशराजयुद्धवर्णने विहितं वर्तते। एवमेव अनेके प्रसङ्गाः ऋग्वेदे सन्ति यत्र क्वचित् राज्ञाम् उल्लेखः प्राप्यते, क्वचित् ऐतिहासिक्यः घटनाः तत्र उल्लिखिताः सन्ति। अत एव अस्माकं या परम्परा वर्तते तत्र वेदे तु सर्वं वर्तते एव, इतिहासोऽपि तत्र वर्तते एव। अत एव प्राचीनतमस्य इतिहासस्य यदा विकासरेखां वयं विचारयामः तदा ऋग्वेदे एव इतिहासस्य प्रवर्तनं जातम्। इतिहासनिरूपणमपि वस्तुतः न केवलं सिद्धान्तदृष्ट्या कः इतिहासः, अपि तु इतिहासस्य तत्र निरूपणमपि प्रायोगिकदृशापि इतिहासनिरूपणं तत्र वेदेभ्यः एव आवेदेभ्यः प्रावर्तते इति वयं वक्तुं शक्नुमः। कानिचित् वयम् उदाहरणानि दातुं शक्नुमः। यदा यज्ञानाम् आयोजनं भवति स्म तत्र यज्ञावसरे आख्यानानां प्रस्तुतयः अजायन्त। एतादृशानि आख्यानानि ब्राह्मणग्रन्थेषु बहुत्र सूचितानि सन्ति। यथा ऐत्रेयब्राह्मणे शुनशेपस्य आख्यानं प्रदत्तं वर्तते। एतादृशानि आख्यानानि अश्वमेधादिषु यज्ञेषु प्रस्तूयन्ते स्म। एतेषु आख्यानेषु प्राचीनतमः इतिहासः अस्माकं वर्तते। एवमेव ऋग्वेदे पुरुरवोर्वशी संवादः वर्तते। पुरुरवा तु सोमवंशीयः राजा वर्तते, तस्य इतिहासः कश्चन प्रसिद्धः वर्तते। शतपथब्राह्मणे सः इतिहासः विस्तरेण वर्णितः। अत एव वेदेषु इतिहासस्य बीजानि यानि निक्षिप्तानि ब्राह्मणग्रन्थेषु तानि अङ्कुरितानि इति वयं वक्तुं शक्नुमः। एवमेव वेदेषु बह्वीनां जनजातीनां जीवनचर्यायाश्च वर्णनं प्राप्यते। ऋग्वेदे देवासुरसङ्ग्रामाः वर्णिताः। भारतीयाः ये विद्वांसः सन्ति ते एतेषां सङ्ग्रामाणां प्रतीकतां प्रतिपादयन्ति, किन्तु पाश्चात्याः प्राच्यविद्याविदस्तु इन्द्रादिदेवानां दस्युभिः पणिभिः व्रात्येभ्यः असुरेभ्यो यानि युद्धानि ऋग्वेदादिसंहितासु वर्णितानि तत्र इतिहासमेव गवेषयन्ति। आर्याणाम् आर्येतरजातिभिः सङ्घर्षस्य ऐतिहासिक्यः घटनाः तत्र निरूपिताः इति ते कथयन्ति। भारतीयः विद्वांसः युद्धानां निरूपणे यज्ञसम्पादकानां यज्ञविरोधिनां च मध्ये सङ्घर्षं पश्यन्ति, न वास्तविकं युद्धं, किन्तु अन्ये ये आधुनिकाः गवेषकाः सन्ति ते तत्र वास्तविक्यः घटनाः अपि ऐतिहासिक्यः घटनाः अपि सूचिताः इति तेषां व्याख्यां कुर्वन्ति एतादृशप्रसङ्गानां। सुदासस्य दाशराजयुद्धं वस्तुतः ऐतिहासिकी एव घटना बभूव। भरतवंशीयो राजा सुदासः ऋग्वेदे बहुत्र उल्लिखितः, तस्य युद्धानि नैकत्र वर्णितानि। अस्मिन् प्रसङ्गे अस्मिन् दाशराजयुद्धे ये गणाः सम्मिलिताः तेषां गणानां वर्णनं तत्र ऋग्वेदे प्राप्यते। अत एव इतिहासः कश्चन विशिष्टः इतिहासः दाशराजयुद्धप्रसङ्गे ऋग्वेदे वर्णितः इति तु निश्चितमेव। एवमेव जनजातीनां वर्णनं ऋग्वेदे प्राप्यते। यथा विषाणिनो जनाः तत्र उल्लिखिताः। आधुनिकानां विदुषां मतेन विषाणद्वयं मस्तके धारयन्तः एते केचन जनजातीयाः अभवन् इति एतादृशी व्याख्या। एवमेव वसिष्ठविश्वामित्रयोर्मध्ये स्पर्धा काचन जायते इति ऋग्वेदे वर्णितम्। एतादृश्यः ऐतिहासिक्यः घटनाः तत्र वर्णिताः सन्ति। विश्वामित्रः कथम् ओघपरिप्लुतयोः विपाशतुद्रिनद्योः तरणे सुदासस्य साहाय्यम् अकरोत् इत्यपि प्रसङ्गः ऋग्वेदे वर्णितः। अत एव वस्तुतः नैकेषु सूक्तेषु इतिहासः ऋग्वेदे प्रतिफलितः वर्तते। अस्मिन् दाशराजयुद्धस्य यद् वर्णनं सूक्ते प्राप्यते तत्र
पञ्चमे मन्त्रे राजा सुदासः सिन्धोः अपरं पारं गन्तुकामः आसीत्। इन्द्रस्तस्य कृते सिन्धोः अगाधं जलं सुगाधं सहजं तरणीयं च विहितवान् इति तत्र उक्तं वर्तते। अत्र परुष्णी सम्प्रति या रावी नदी इति उच्यते, तस्याः परुष्णी नद्याः तटं कथं प्राप्तवान् अपरं तटम् इति वर्णनं कृतं वर्तते। एवम् अत्र नानाजातयः ये तत्र सम्मिलिताः अभवन् तस्मिन् युद्धे तेषां वर्णनं प्राप्यते। उच्यथः शिम्युश्च इति तत्र उल्लेखः प्राप्यते। राज्ञः सुदासस्य उच्यतः शिम्युः शत्रुः अभवताम् इति तत्र अनुमानं जायते। राज्ञः सुदासस्य शत्रुषु मुख्यतया तत्र त्रत्सुः नाम गणः तत्र उल्लिखितः। अत एव बहुषु मन्त्रेषु ये राजानः तेषां शत्रवः तेषां युद्धानि इति वर्णितानि सन्ति। तथैव षष्ठे मन्त्रे तुर्वशोः मत्स्यजनानाम् अग्रे गमनं, भृगूणां द्रुह्यूणां मित्रजनानां च अस्मिन् युद्धे साहाय्यं। नानाजातयः अन्येपि ये जनाः तत्र सम्मिलिताः पक्थाः, भलानाः, अलिनाः, विषाणिनः, शिवाश्च इति पञ्चगणाः तत्र त्रस्सोः गवाम् अपहरणं कृतवन्तः इति वर्णितम्। एतत् यत् सूक्तं वर्तते सप्तममण्डलस्य तद् अवश्यमेव इतिहासदृष्ट्या अत्यन्तं महत्त्वपूर्णं वर्तते। तस्य कानिचित् उद्धरणानि अवश्यम् अस्माभिः अवलोकनीयानि। प्राचीनतमः इतिहासः अस्माकं तत्र वर्णितः वर्तते। तत्र युद्धे कथं क्षतिः जाता, शत्रुपक्षस्य अनूनां द्रुह्यूनां च 6,000 सैनिकाः हताः इति 14 मन्त्रे वर्णितं वर्तते। सुदासस्य सेनायां केवलं 66 वीराः आसन्। तैरेव वीरैः कथं 1,000 शत्रवः हताः इति 17 मन्त्रे कविः वर्णयति। एवं तत्र युद्धस्य प्रत्यक्षद्रष्टमिव वर्णनं क्वचित् ऋषिणा अत्र अस्मिन् सूक्ते विहितं वर्तते। 24तमे मन्त्रे वसिष्ठः स्फीतया स्ववाचा सुदासस्य यशः वर्णयति। सुदासः विजयी जातः, तस्य यशः कथं प्रससार इत्यपि सः सूचयति। तत्रैव युद्धामणिर्नाम कश्चन शत्रुः सुदासेन हतः इत्यपि सूचितं वर्तते। अत एव यद्यपि आधुनिक्या दृष्ट्या वर्तमान ऐतिहासिकदृष्ट्या वैदिककालः प्रागैतिहासिककालः वर्तते, आधुनिकैः मानदण्डैः इतिहासस्य सुस्पष्टं परिज्ञानं ये प्रसङ्गाः वेदेषु इतिहासतया वर्णिताः सन्ति, सुस्पष्टं परिज्ञानम् इतिहासस्य आधुनिकदृष्ट्या तैर्न भवति। किन्तु इतिहासस्य प्राचीनतमं निदर्शनम् अवश्यमेव एतेभ्यः प्रसङ्गेभ्यः अस्माभिः विधातुं शक्यते। अत एव न केवलं राजनैतिकः इतिहासः, न केवलं राजानां शासनं युद्धानि च, अपि तु सांस्कृतिकं, धार्मिकं, भौगोलिकं चापि इतिहासस्य स्वरूपम् उन्मीलितं भवति संहिताभिः। यतोहि तत्र कास्काः नद्यः प्राचीनकाले प्रावहन् इति विशदं वर्णनं ऋग्वेदे वर्तते। यत् उद्धरणम् अत्र प्रदीयते अत्यन्तमेव रमणीयं वर्तते। इमे मे गंगे यमुने सरस्वती शुतुद्रिस्तोमं सचता परुष्णया असिक्न्या मरुद्व्रधे वितस्तयार्जिकीये शृणुय्या सुषोमया तुष्टामया प्रथमं या तत्रे सर्जुः सुसर्त्वा रसया श्वेत्यया त्वं सिन्धो कुभया गोमतीं कुभुं मेहल्वा सरथं याभिरीयसे। इदं भौगोलिकं स्वरूपम् इतिहासस्य, भौगोलिकः यः इतिहासः उच्यते सः इतिहासः अत्र सम्यक् वर्णितः वर्तते। पर्वतानां नानाप्रदेशानां वर्णनं वेदेषु प्राप्यते। इत्थम् इतिहासस्य विविधाः तत्र पक्षाः संहितासु वा उन्मीलिताः भवन्ति। साकल्येन सङ्ग्रहरूपेण एतद्वयं वक्तुं शक्नुमः यत् अस्माभिः इतिहासस्य विशिष्टं यद्रूपं वर्तते भारतीयपरम्परायां तस्य विचारः कृतः। पाश्चात्य इतिहासबोधेन तस्य कः भेदः किं वा तारतम्यं वैशिष्ट्यम् इति अस्माभिः अवलोकितम्। इतिहासः अस्माकं परम्परायां संस्कृतसाहित्ये वर्तते, किन्तु विशिष्टं यद्रूपं, व्यापकतरं यद्रूपम् इतिहासस्य वर्तते अस्मत्परम्परासम्मतं तद्रूपम् उन्मीलितं वर्तते। तस्य उन्मीलनं वेदेषु जातं, संहितासु जातं, पुराणेष्वपि तस्य विकासः सञ्जातः। आगामी पाठ्यांशे यथा वेदेषु प्राचीनतमं रूपं, सूक्ष्मतमं रूपं वा इतिहासस्य उन्मीलितं, तथैव पुराणेषु तस्य विकासः कथं सञ्जातः इति वयम् अवलोकयामः। धन्यवादाः।